व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। अद्य पूर्वलुङ्गि चास्मे इति सूत्रस्य अनन्तरं वर्तमाने लट् इति सूत्रस्य व्याख्यानं भवति। पूर्वलुङ्गि चास्मे इति सूत्रस्य किं तात्पर्यम् इति विषये विचारयामः वयं काशिकाशास्त्रदृष्ट्या। तत्र काशिकाकारः कथयति, अनद्यतनग्रहणम् इह मण्डूकप्लुत्यानुवर्तते। पूर्वलुङ्गि चास्मे इतः पूर्वं नन्वोर्विभाषा ननौ पृष्ठप्रतिवचने अपरोक्षे च लट्स्मे परोक्षे लिट् विभाषा साकांक्षे न यदि अभिज्ञावचने लृट् एतानि सूत्राणि सन्ति। एतेभ्यः पूर्वम् अनद्यतने लङ् इति सूत्रं वर्तते। अनद्यतने लङ् इति सूत्रेण या इति सूत्रात् अनद्यतने इत्यस्य अत्र अभिज्ञावचने लृट् न यदि विभाषा साकांक्षे परोक्षे लिट् इत्यत्र यद्यपि अनुवृत्तिर्भवति, एवमेव हषश्वतोर् लङ् च प्रश्ने चासन्नकाले इत्यभवति। एवमेव लट्स्मे इत्येतत् सूत्रमपि। किन्तु ननौ पृष्ठप्रतिवचने इति सूत्रे नन्नोर्विभाषा इति सूत्रे च अनद्यतने इति पदस्य अनुवृत्तिर्न भवति। अतएव अत्र मण्डूकप्लुति इति न्यायदृष्ट्या अत्र अनुवर्तनं भवति। यथा मण्डूकः उत्प्लुत् उपप्लुत्य गच्छति, तथैव अनद्यतनम् इत्यपि पदम् अत्र पूर्वसूत्रद्वयं तत्र उत्प्लुत्य अर्थात् ननौ पृष्ठप्रतिवचने ननोर्विभाषा इति सूत्रद्वयं तत्र उत्प्लुत्य पूर्वलुङ्गि चास्मे इति सूत्रे अनुवर्तते। पुरा शब्दे उपपदे स्म शब्दवर्जिते भूतान्यद्यतने अर्थे विकल्पेन लुङ् लकारः भवति, पक्षे लट् लकारः भवति। यतोहि इतः पूर्वम् अत्र लट्स्मे इति सूत्रात् लट् इत्यस्यापि अनुवृत्तिर्भवति। ताभ्यां मुक्ते पक्षे यथा विषयम् अन्येपि प्रत्ययः भवन्ति, अर्थात् यदा एतेषां स्वरूपं न भवति, एतेषां प्रवृत्तिर्न भवति, तदा पक्षे यथा प्राप्तं यथा विषयं यथा प्राप्तम् अन्ये प्रत्ययाः भवन्ति। यथा अत्र प्रयोगः वर्तते, वसन्ति इह पुरा छात्राः। अत्र पुरा इति योगे अत्र लट् लकारः भवति, न वसन्ति इति भवति। पक्षे अत्र लुङ् भवति, अवासुः पुरा छात्राः। अवसन्निः पुरा छात्राः लट् लकारोऽपि भवति। ऊषुरिः पुरा छात्राः अत्र लिट् लकारोऽपि भवति। अर्थात् लट् लकारस्य विधानं पूर्वं यतोहि जायते सामान्येन अनेनैव सूत्रेण। अतः अत्र वसन्तिः पुरा छात्राः इति प्रयोगः अत्र दत्तः वर्तते। अनन्तरं यतोहि लुङ् लकारस्यापि अत्र प्रयोगः भवति इति अवासुः पुरा छात्राः इति।
अनन्तरं लट्लकार लङ्लकारस्य प्राप्तिः वर्तते कृत्वा वसन्निः पुरा छात्राः एवमेव यतोहि परोक्षान्यद्यतनम् इति मत्वा अत्र ऊषुः ये पुरा छात्राः एवं रूपेण अत्र एतेषां लकाराणाम् अत्र विधानं जातं तेन एतानि रूपाणि अत्र वाक्यस्य भवन्ति। अस्म इति किं नडेन स्म पुरा धीयते स्म भिन्न स्थले यत्र स्म इत्यस्य प्रयोगः नास्ति तस्मिन् विषये पूर्वसूत्रेण कार्यं कृतं वर्तते। यत् स्म इत्यस्य प्रयोगः वर्तते तत्र तु एतसूत्र न प्रवर्तते। फलतः तत्र केवलं लट् लकारस्य प्रयोगः भवति। तत्र सूत्रं वर्तते लट् स्मे इति सूत्रेण तेन नडेन स्म पुरा धीयते इत्यत्र लट् लकारः भवति। एवं विचारः अत्र काशिका ग्रन्थे तस्मिन् सूत्रे सञ्जातः। अत्र भाष्यकारः एतत् सूत्रं कया रीत्या तत्र विचारयति तावत् वयं विचारयामः। यथा भवन्तः जानन्ति एकं सूत्रं वर्तते ह शश्वतोर्लङ् च भूतान्यद्यतनपरोक्षे अर्थे लिटि प्राप्ते ह शश्वत् एतयोः पदयोः सतोः धातोः अत्र लङ् लकारः भवति चकारात् लिट् लकारश्च भवति इति वर्तते। एवमेव तत्र अपरं सूत्रं वर्तते यत् अत्र पूरी लुङि चास्मे इति इत्यस्य विचारः भवत्येव। एवं पुरा इति शब्दोऽपि अस्ति। पुरा इति विषये पुरा इत्यस्य प्रयोगेऽपि तत्र कार्यं भवति इति कृत्वा अत्र वार्तिकम् आयातं ह शश्वत् लक्षणात् पुरा लक्षणः भवति विप्रतिषेधेन। यत्र ह इति उपदेशति शश्वत् इति उपपदेशति कार्यं प्राप्नोति हशश्वतोर् लङ् च इति सूत्रेण। एवं पुरा इति उपपदेशति यत् कार्यं प्राप्नोति तत्र उभयोः कार्ययोः प्राप्तयोः सतोः अत्र विप्रतिषेधेन पुरा लक्षण अर्थात पुरा उपपदे यत् कार्यं भवितव्यं तत् कार्यं भवति इति अयं विचारः आगतः। तत्र समेषाम् उदाहरणमपि भाष्यकारः प्रस्तौति। यथा ह शश्वलक्षणस्य अवकाशः इति ह अकरोत् इति ह चकार इति ह इति प्रयोगे अत्र प्रयोगः वर्तते। एवं शश्वत् अकरोत् शश्वत् चकार इति शश्वत् उपपदस्य अत्र अयं प्रयोगः वर्तते। अतः अत्र लङ् लकारोऽपि भवति तत्र लिट् लकारोऽपि भवति। पुरा लक्षणस्य अवकाशः रथेन अयं पुरायाति रथेन अयं पुरा अयासीत् इति तत्र लट् लकारः लुङ् लकारः इत्यस्य अवकाशः पुरा लक्षणस्य विषयः वर्तते। इह उभयं प्राप्नोति रथेन शश्वत् पुरा याति रथेन शश्वत् पुरा अयासीत्। अत्र रथेन अत्र ह इति शब्दस्यापि उपपदत्वेन प्रयोगः शश्वत् इत्यस्यापि पुरा इत्यस्यापि प्रयोगः वर्तते। तेन लट् लकारे सति याति इति भवति। अनन्तरं तत्र पक्षे अयासीत् इति भवति। अत्र केन कार्यं स्यात् इति धिया अत्र भाष्यकारः एतद्वार्तिकरीत्या कथयति यत् पुरा लक्षणः यत् कार्यं भवति तत् विप्रतिषेधेन भवति तेन पुरा लक्षणः भवति विप्रतिषेधेन इति अत्र व्यवस्थां दत्तवान्। स्मः सर्वेभ्यो विप्रतिषेधेन किन्तु स्म लक्षणात् चेत् कार्यं प्राप्नोति तर्हि ह उपपदेशति शश्वत् उपपदेशति पुरा इत्युपदे यानि कार्याणि भवन्ति तानि सर्वाणि प्रवाद्य विप्रतिषेधेन स्म लक्षणः यत् कार्यं लक्षणं यत् कार्यं तद् भवति। अतः उच्यते स्म लक्षणः सर्वेभ्यः विप्रतिषेधेन भवति। ह शश्वत् लक्षण पुरा लक्षणाच्च ह लक्षण शश्वत् लक्षणात् पुरा लक्षणात् च कार्यात् स्म लक्षणः शास्त्र विशेषः सर्वेभ्यः भवति विप्रतिषेधः। एतेषां समेषां तत्र उदाहरणानि अपि प्रयच्छति
भाष्यकारः ह शश्वत लक्षणस्य अवकाशः इति ह अकरोत् इति ह चकार शश्वत इत्यस्य शश्वत अकरोत् शश्वत चकार पुरलक्षणस्य अवकाशः रथेन अयं पुरा याति रथेन अयं पुरा अयासीत् स्म लक्षणस्य अवकाशः धर्मेण स्म कुरवो युध्यन्ते इति सर्वोपम वर्तते। यतोहि स्म लक्षणे अत्र केवलं लट् लकारे लट् स्मे इत्यनेन भवति इति कृत्वा अत्र केवलं लट् लकारस्यैव प्रयोगः अत्र दत्तः वर्तते। इह सर्वं प्राप्नोति न ह स्म वै पुरा शश्वत अग्निः अपरशु वृक्णं दहति। अत्र न इत्यस्य प्रयोगः ह इत्यस्यापि स्म इत्यस्यापि पुरा इत्यस्यापि शश्वत इत्यादि प्रयोगः वर्तते। तो अग्निः अपरशु वृक्णं दहति इत्यत्र अत्र स्म लक्षणः लट् लकारस्य प्रयोगः भवति वृत्तिषेधेन। इत्थम् अत्र विचारः तस्मिन् सूत्रे भाष्यकारेण अत्र प्रदत्तः वर्तते। अग्रे तत् सूत्रं वर्तते विवेचनाय वर्तमाने लट्। एतस्य प्रयोगः सिद्धान्तकौमुद्यां लघु सिद्धान्तकौमुदी वर्तमान क्रियावृत्ते धातु लट् स्यात् इति तस्य अर्थः दत्तः वर्तते। वर्तमान काले वर्तमानः यः विद्यमानः यः धातुः तस्मात् धातोः लट् लकारस्य प्रयोगः भवति। अत्र काशिकाकारः किम् अत्र व्याख्यानं प्रस्तौति एतस्मिन् विषये तत्र तावत् अन्येषां शास्त्रकाराणां कीदृशः विचारः तावत् वयं विचारयामः। अत्र काशिकाकारः कथयति प्रारब्धः अपरिसमाप्तश्च वर्तमानः। यः किस्य कालस्य तथा आरम्भः वर्तते किन्तु परिसमाप्तिः नास्ति एवं भूतः यः कालः सः वर्तमानः कथ्यते। तस्मिन् वर्तमाने अर्थे वर्तमानात् धातोः लट् प्रत्ययः भवति अर्थात् लट्कारः भवति। पचति पठति इत्यादि रूपाणि अत्र दत्तानि वर्तन्ते। अत्र पदमञ्जरीकारः रदत्तः वर्तमान पदार्थं विवेचन कथयति अधिश्रयणादि अधश्रयण पर्यन्तम् ओदन फलावच्छिन्नः वितत रूपः व्यापार निचयः पचेः अर्थः एवं सर्वत्र स यावता काले निवर्तते स कालः वर्तमानः तद योगात् वर्तमानः धात्वर्थः इत्यर्थः। अर्थात् यथा पचति इति प्रयोगे कुत्र भवति अधिश्रयणादि यदा स्थाल्याः अधिश्रयणं चिल्लोपरि भवति अनन्तरं यावत् अधाश्रयणं न भवति। अधाश्रयणं कदा भवति यदा तत्र तण्डुलपाके सति सः ओदनं सम्पद्यते तदा तत्र भवति। अतएव तत्र ओदन फलावच्छिन्नः अर्थात ओदन रूप फल प्राप्ति पर्यन्तः यह वितत रूपः व्यापार निचयः व्यापार समुदायः स एव पचेः अर्थः। तावत् काले वर्तमानः यः कालः सः वर्तमानकालः उच्यते। अतएव एवं सर्वत्र स यावता काले निवर्तते सः कालः वर्तमानः तद् योगात् वर्तमानः धात्वर्थः भवति। तेन निष्पन्नस्य अर्थस्य भूतत्वात् अनिष्पन्नस्य भावित्वात् निष्पन्ना निष्पन्न व्यतिरेकेण राश्यन्तरस्य अभावात् वर्तमानाभावः इति चोद्यं परिहृतम्। यह ध्ययने प्रवृत्ता यदा भोजनादि क्रियां कुर्वन्तः न अधीयते तदा अधीयते इति प्रयोगः न भवति। एवं रूपेण अत्र विचारः अग्रे तत्र कृतं वर्तते यत् आफल निष्पत्तेः अध्ययनम् अपरिसमाप्ति समाप्तम् अन्तरालावर्तितु भोजनादिकं नान्तरीयं तस्यैव अवयव क्रिया यमपि भवान् मुक्त संशयं वर्तमानकं न्यायं मन्यते भुङ्क्ते देवदत्तः इति अत्रापि अवश्यं भुञ्जानः सति जलपति पानीयं पिबति तत्र च चेद युक्ता वर्तमानकालता इहापि युक्ता स्यात् इति तत्र हरदत्तेन समाहितम्। एवं विचारः अत्र हरदत्तेन वर्तमानकालस्य विषये कृतः वर्तते सः विचारः। अधुना वयं भाष्यदृष्टा विचारः क्रियते।
भाष्ये कीदृशः विचारः इत्यस्मिन् विषये अत्र वर्तमाने लट् इति सूत्रविषये भाष्यकारः वर्तमानकालं लक्षयति। प्रवृत्त्यस्य अविरामे शिष्या भवन्ति अवर्तमानत्वात्। प्रवृत्तस्य अविरामे, प्रवृत्तस्य कार्यस्य यदा यावत् अविरामः शासितव्या भवन्ति। इह अधीमहे, इह वसामः, इह पुष्यमित्रं याजयामः, एवं भूता क्रिया तादृश क्रियोपलक्षितः कालः वर्तमान कालः क्रियते। किं पुनः कारणं न सिद्ध्यति? अवर्तमानत्वात्। अवर्तमानत्वात् तत्कार्यं न सिद्ध्यति। अतः अत्र प्रमाणपदार्थः इति वर्तते। कैयटोपि एतस्मिन् विषये कथयति, इह अधीमहे इत्यध्ययनं प्रवृत्तं प्रारब्धं न च तद्विरतं। यदा च भोजनादिकां क्रियां कुर्वन्तः नाधीयते तदा अधीमहे इति प्रयोगः न प्राप्नोति। अर्थात यावत् कार्यं तस्मिन् तत्र क्रियावच्छिन्ने काले भवति तत्कार्यं तत्र वर्तमानकालं भवति। तस्य अपकाले तस्य क्रिया यत्र आरम्भः वर्तते किन्तु अपरिसमाप्तिर्वर्तते। परिसमाप्तिर्नास्ति इति कृत्वा तादृशक्रियावच्छिन्नकालः तत्र वर्तमानकालः भवति। अत्र लट् इति यत् कथितं वर्तते, तो तस्य लट् इति संज्ञा कथं वर्तते? सा लटः पूर्वाचार्य संज्ञा, लटः इति पूर्वाचार्य संज्ञा वर्तते। अग्रे तत्र वार्तिकमस्ति, नित्यप्रवृत्ते च कालाविभागात् नित्यप्रवृत्ते च शासितव्या भवन्ति। नित्यप्रवृत्ते या सा क्रिया शासितव्या भवन्ति, शासितव्या भवति। तिष्ठन्ति पर्वताः स्रवन्ति नद्यः इति। अत्र नित्यप्रवृत्ते तत्र क्रिया तत्र शासितव्या भवन्ति, शासितव्या भवति। यदा तिष्ठन्ति पर्वताः स्रवन्ति नद्यः, नित्यं तत्र पर्वताः तिष्ठन्ति, नित्यं नद्यः स्रवन्ति इत्यर्थः। किं पुनः कारणं सिद्ध्यति? काल अविभागात्। यतो हि कालस्य विभागः एव नास्ति चेत् प्रश्रवणक्रिया नदीनां स्थितिक्रिया पर्वतानां कदाचित् अवरुद्धा भवेत् कस्मादपि कालात्, स च कालः ज्ञातः स्यात्, तर्हि तस्य ततः पूर्वं प्रागभावकालः स्थितः स्यात्। एवं तत्र भविष्यत्कालः स्यात्। कदाचित् एते पर्वताः नष्टाः स्युः, पृथ्वी नष्टा स्युः, अत्र स्रोतस्यः नष्टाः स्युः, तदनन्तरं तस्य भूतकालः स्यात्। किन्तु तथा नास्ति। न तु भविष्यत्कालः वर्तते, न च भूतकालः भवितुमर्हति। अतः तस्मिन् विषये नित्यप्रवृत्तिविषये तिष्ठन्ति पर्वताः स्रवन्ति पत्यः इत्यत्र सदैव तत्र नित्यप्रवृत्तेः सत्त्वात् प्रारब्धः परिसमाप्तत्वरूपं लक्षणम् अत्र श्रवणक्रियायां स्थितिक्रियायां न संघटते इति कृत्वा कथं वर्तमानकालता अत्र भवितुमर्हेत् इति प्रश्नः। अतएव अत्र प्रश्नः भवति, किं पुनः कारणं न सिद्ध्यति? उच्यते कालस्य अविभागात्। इह भूत भविष्यत् प्रतिद्वन्द्वो वर्तमान कालः वर्तते, न च अत्र भूत भविष्यन्तौ कालौ तत्र भवतः। तर्हि कथम् अत्र स्यात् वर्तमान कालत्वम् इति प्रश्नः भवति। एतस्मिन् विषये कैयटः व्याख्याति भाष्यग्रन्थं। पर्वताः तिष्ठन्ति इत्यादौ स्थानादेः सर्वदा सद्भावात् साध्यत्वाभावात् क्रियारूपत्वाभावात् तद्धर्मस्य वर्तमानस्यापि अभावः इति भावः। एवं भूतेपि साध्यस्य अर्थस्य अनित्यत्वात् अवश्यं भविष्यत्वेन भाव्यम् उत्पन्नस्यापि नाशात् भूतत्वेन भूत भविष्यत् प्रतिद्वन्द्व वर्तमानः धात्वर्थः नित्यप्रवृत्तेस्य भूत भविष्यत्वाभावात् वर्तमानत्वाभावः क्रियारूपत्वाभावश्च इत्यर्थः इत्थं व्याख्यातवान् कैयटः एतस्य
भाष्यग्रन्थस्य व्याख्यानं कृतवान्। अग्रे तत्र भाष्यकारः समादधाति यत् न्यायत्वारम्भानपवर्गात्। न्यायात् एषा वर्तमानकालतः, एषा वर्तमानकालः तत्र न्यायः वर्तते। कुतः? आरम्भानपवर्गात्। आरम्भः अत्र अनपवृत्तः एष एव च नाम न्यायः वर्तमानकालः यत्र आरम्भः अनपवृत्तः। अर्थात यत्र वर्तमानकालः यत्र आरम्भः अनपवृत्तः वर्तते, अविज्ञातः वर्तते, अस्यावस्थायामपि तत्र वर्तमानकालः तस्य न्यायः भवति। अस्ति च मुक्तसंशये विरामः। यं खल्वपि भवान् मुक्तसंशयं वर्तमानकालं न्यायं मन्यते तद्विषये उच्यते भुङ्क्ते देवदत्तः तेन एतत्तुल्यं। यथा भुङ्क्ते देवदत्तः एवं तिष्ठन्ति पर्वताः इति भवति, स्रवन्ति नद्यः इति भवति। सोऽपि हि अवश्यं भुञ्जानः हसति वा जलपति वा पानीयम् अपीवति। सः अपि देवदत्तोऽपि न केवलं भुङ्क्ते अपि तु भुञ्जानः हसति, भुञ्जानः जलपति, भुञ्जानः पानीयं पीवति। तो यद्यत्र युक्ता वर्तमानकाला दृश्यते भुङ्क्ते देवदत्तः इत्यत्र भुञ्जानः हसति जलपति पानीयं पिबति इत्यत्रापि तादृशं वर्तमानकालत्वम् अत्र दृश्यते। इहापि तर्हि युक्ता दृश्यतां पर्वतः सन्ति, तत्र सरितः वहन्ति इत्यादि स्थलेषु। यद्यत्र उक्ता वर्तमानकालतः दृश्यते इहापि तत् युक्ता वर्तमानकालतः अत्र न्यायं। यथा अध्ययनं यथा प्रवृत्तं न चोपरतं तदा तस्य भोजनादि क्रियानन्तरीयकत्वात् अव्यवधायिका भवति। अथवा अध्ययनस्य अवयवक्रिया एव वर्तते। प्रमाणं किमस्ति एतस्मिन् विषये? तत्र भर्तृहरेः कारिकाः अत्र काश्चन दीयन्ते कैयटेन। व्यवधानम् इवोपैति निवृत्त इव दृश्यते क्रिया समूह भुज्यादि अंतराल प्रवृत्तिभिः। तो अंतराल प्रवृत्तिभिः क्रिया समूह व्यवधानम इव उपैति निवृत्त इव च दृश्यते। तो भुज्यादि अंतराल प्रवृत्तिभिः क्रिया समूह व्यवधानम इव प्राप्य दृश्यते, निवृत्त इव दृश्यते, न च विच्छिन्न रूपोपि दृश्यते। फलतः सः अविरामात् निवर्तते। अविरामात् तत्र अविरामः कदाचित् न भवति, अविरामात् निवर्तते। सर्वत्रैव क्रियान्वयेन संकीर्णेव उपलभ्यते। क्रियान्येन सर्वत्रैव क्रिया अन्येन संकीर्णा इव उपलभ्यते। तदंतराल दृष्टा वा सर्वैव अवयवक्रिया तथा सर्वैव अवक्रियाः अंतराल दृष्टा भवन्ति। अथ च सादृश्यात् भेदे सति तु सादृश्यात् तदंगत्वेन गृह्यते। यत्र भेदः भवति तत्रापि सादृश्यात् तदंगत्वेनापि सा क्रिया दृश्यते। एवं रूपेण क्रिया विषये व्याख्यानं भगवता भर्तृहरिणा अत्र कृतं वर्तते, यस्य उल्लेखः कैयटेन कृतः वर्तते। अग्रे तत्र भाष्यकारः कथयति एषु स्थलेष्वपि क्रिया विभागः कर्तुं शक्यते। कथं कर्तुं शक्यते? उच्यते सन्ति च काल विभागः। सन्ति च खल्वपि काल विभागः तिष्ठन्ति पर्वताः स्थास्यन्ति पर्वताः तस्थुः पर्वताः इति प्रयोगः भवति। पर्वताः तिष्ठन्ति इति वयं वदामः, अग्रे पर्वताः स्थास्यन्ति इत्यपि वदामः। पर्वतः बहुकालात् अत्र तस्थुः इत्यपि वदामः। तर्हि वर्तमानकालस्य प्रयोगः वर्तते, भविष्यत्कालस्य प्रयोगः वर्तते, भूतकालस्य प्रयोगः वर्तते इति प्रयोगः दृश्यते। प्रश्नः भवति किं शक्ष्यन्ते एते शब्दाः प्रयोक्तुम् इत्यतः सन्ति कालविभागः इति। कालविभागः सन्ति इति विहाय
किम सम्यक्तया तर्क दृष्ट्या एतद् वक्तुं शक्यते यत् पर्वताः स्थास्यन्ति, पर्वताः तस्थुः, पर्वताः तिष्ठन्ति। कथमेवं भूताः प्रयोगः अत्र कर्तुं शक्यते? समाधानम् एतस्य भाष्यकारः कथयति, न अवश्यं प्रयोगादेव, केवलं प्रयोगादेव एषः प्रयोगः न भवति। हेतु भूत भविष्यत् वर्तमानानां राज्ञां याः क्रियाः ताः तिष्ठतेः अधिकरणम्। अत्र तिष्ठतेः अधिकरणं किमस्ति? तत्कालावच्छेदेन राज्ञां याः क्रियाः सन्ति, यदा पर्वताः तस्थुः, रामस्य समये पर्वताः तस्थुः, तो राम प्रशासन क्रिया संबद्धा सा स्थिति क्रिया तत्र कथिता भवति। तत्र वर्तमान काले अपि पर्वताः सन्ति, तो वर्तमान काले यः राजा वर्तते तस्य याः क्रियाः तादृश क्रियावच्छेदेन अत्र पर्वतानां तत्र स्थितिरस्ति इति कृत्वा वर्तमानकालत्वं तस्य आयाति। एवं राज्ञः ये पुत्रादयः सन्ति तेषां कालेऽपि पर्वताः स्थास्यन्ति इति कृत्वा तन्निरूपित क्रिया निरूपित स्थितिः तेषां पर्वतानां भवितुम् अर्हिष्यति इति कृत्वा तत्र भविष्यत्कालस्य प्रयोगः। अत एव अत्र भाष्यकारः समादधाति, भूत भविष्यत् वर्तमानानां राज्ञां याः क्रियाः ताः तिष्ठतेः अधिकरणम् इह तावत् तिष्ठन्ति पर्वताः इति। सम्प्रति ये राजानः तेषां याः क्रियाः तासु वर्तमानासु अत्र पर्वताः तिष्ठन्ति एव स्थास्यन्ति पर्वताः इत्यत्रापि ये तस्मिन् समये ये राजानः भविष्यन्ति तेषां याः क्रियाः तासु स्थितासु तासां क्रियाणां तत्र सत्सु स्थास्यन्ति पर्वताः। इतः उत्तरं ये राजानः भविष्यन्ति तेषां याः क्रियाः तासु भविष्यन्तीषु ताः एवं तस्थु पर्वताः इत्यत्रापि ये राजानः बभूव तेषां याः क्रियाः तासु अतिक्रान्तासु इति तस्थु इति क्रियाप्रयोगः। एवं अत्र सम्यक्तया भाष्यकारेण भूतत्वं वर्तमानत्वं भविष्यत्वं च प्रतिपादितम्। अत्र तासां तत्र पर्वतादीनां स्थितिविषये पर्वताः सन्ति, पर्वताः तिष्ठन्ति, पर्वताः स्थास्यन्ति, पर्वताः तस्थुः इति विषये तत्र समाहितं। तत्तत्र राज्ञां क्रियाम् आदाय एव। अत्र नागेशभट्ट कैयटः अत्र कथयति, प्रसिद्ध परिमाणा क्रियैव क्रियांतर परिच्छेदात् कालः। प्रसिद्ध परिमाणा या क्रिया सा क्रियैव क्रियांतर परिच्छेदात् कालः इत्युच्यते। तत्र राज्ञां स्थितिः भूतादि भेदेन भिन्ना पर्वतादि स्थित्यादेर भेदिका क्रियारूपत्वं कालत्रयोगश्च उपपन्नः इत्युक्तम्। अत्र हरिकारिकामपि प्रस्तौति कैयटः, परतः भिद्यते सर्वम् आत्मा तौ न विकल्पते। परतः सर्वं भिद्यते, आत्मा तौ न विकल्पते, आत्मनः विकल्पः न भवति। पर्वतादि स्थितिः तस्मात् पररूपेण भिद्यते। प्रसिद्ध भेदा व्यापाराः विरूपावयव क्रिया साहचर्येण भिद्यन्ते स्वरूपावयव क्रियाः। एवं राज्ञां क्रियाम् आदाय एव तत् संबद्धा या क्रिया सा वर्तमान तादृश क्रियावच्छिन्न कालः वर्तमान कालः भूतकालः भविष्यत् कालः इति वक्तुं शक्यते। एवं भूत भविष्यत् वर्तमानस्य प्रयोगः अत्र साधितः भगवता भाष्यकारेण। अग्रे तत्र भाष्यकारः विचारयति आक्षेपेण, अपराहु नास्ति वर्तमानकालः इति। अत्र वर्तमानकालः तथा न भवितुमर्हति। अपि च अत्र श्लोकान् उदाहरन्ति। यतो यत्र पूर्वपुरुषाणां यानि पद्यानि तानि पद्यानि प्रस्तौति भाष्यकारः। न वर्तते चक्रमिषुर्न पात्यते। चक्रमिषुः अत्र इषुः चक्रम इह इषुः चक्रम न पात्यते न वर्तते।
न स्यन्दते सरितः सागराय सागराय सरितः न स्यन्दन्ते कूटस्थोऽयं लोको न विचेष्टितास्ति अयं लोकः तत्र कूटस्थः एकत्रैव स्थितः न विचेष्टितास्ति यो ह्येवं पश्यति सोऽप्यनन्धः यः एवं पश्यति सोऽपि अनन्धः अंधः न वर्तते मीमांसकः मन्यमानः युवा मेधा विसम्मतः काकं स्मेहानुपृच्छति किन्ते पतितलक्षणम् अनागते न पतिते अतिक्रान्ते च काक न यदि सम्प्रति पतसि सर्वो लोकः पतत्ययम् हिमानपि गच्छति अनागतम् अतिक्रान्तं वर्तमानमिति त्रयं सर्वत्र च गतिर्नास्ति गच्छति इति किमुच्यते। तात्पर्यं किमस्ति एतेषां पद्यानां तत्र उच्यते न वर्तते चक्रमिषुः न पात्यते इषुः चक्रम् अत्र न वर्तते चक्रं न वर्तते इषुः न पात्यते इषुः बाणाः न पात्यते सरितः न स्यन्दन्ते सरिता न वहन्ति सागराय सागरं प्रति सरितः न स्यन्दन्ते कूटस्थोऽयं लोकः न विचेष्टिता अस्ति अयं लोकः कूटस्थः एकत्रैव स्थितः न विचेष्टिता अस्ति केवलं चेष्टां न करोति इत्यर्थः यो हि एवं पश्यति सोऽपि अनन्धः यः एवं पश्यति सः अपि अनन्धः अर्थात् अंधः न वर्तते मीमांसकः मेधाविसम्मतः युवा मीमांसकः मन्यमानः स्नेहान् तत्र काकम् इह अनुपृच्छति स्म किन्ते पतितलक्षणम् ते किं पतितलक्षणम् इति काकम् इह अनुपृच्छति स्म अत्र पृष्टवान् काकम् किन्ते पतितलक्षणम् अनागते न पतसि अतिक्रान्ते च काकः अनागते न पतसि अतिक्रान्ते हे काक अनागते न पतसि अतिक्रान्ते च पतसि न पतसि अर्थात अनागते भविष्यत् काले न पतसि अतिक्रान्ते भूतकाले से न पतसि यदि सम्प्रति पतसि सर्वः लोकः अयं पतति यदि सम्प्रति त्वं पतसि तर्हि सर्वलोकः पतति हिमवान् अपि गच्छति अनागतम् अतिक्रान्तं वर्तमानम् इति त्रयम् अनागतम् अर्थात भविष्यत् कालम् अतिक्रान्त अर्थात भूतकालम् वर्तमान इति त्रयम् कालम् हिमवान् अपि गच्छति सर्वत्र च गतिर्नास्ति इति गच्छति इति किमुच्यते यदा सर्वत्र गतिर्नास्ति केवलं वर्तमानस्य स्थितिः वर्तते तर्हि कथं गच्छति इत्युच्यते। एवं अत्र प्रस्तुतिः अर्थात अत्र यः विचारः आगतः तर्हि कथम् एतेषां समेषां कालानां स्थितिः भवति। तत्र भगवता भाष्यकारेणापि अग्रे अन्यत्र ज्ञानेन तद ज्ञानं येषां न तत्र गीतायां कथितं ज्ञानेन तत् यद् अज्ञानं येषां नाशितमात्मनः तेषाम् आदित्य ज्ञानं प्रकाश्यति तत्परम् इति अत्र विचारः। तो ज्ञानेन आत्मनः यत् अज्ञानं नाशितं तेषां ज्ञानम् आदित्यवत् तत्परं प्रकाशयति येन ज्ञानेन आत्मनः अज्ञानं नाशितं वर्तते येषाम् अज्ञानं नाशितं वर्तते तेषां ज्ञानं तत्परम् आदित्यवत् प्रकाशयति। अत्रापि तथैव वर्तमानकालस्य प्रयोगः अत्र दत्तः वर्तते मेधावी चासौ सम्मतः विशेष मेधावी सम्मतः अत्र अग्रे दत्तं वर्तते। एवं अत्र भूयान् विचारः एतस्य विषये अत्र दत्तः वर्तते। एतस्य परिहारम् अत्र प्रस्तौति भाष्यकारः। कीदृशं परिहारम् अत्र प्रस्तौति क्रियाप्रवृत्तौ यो हेतुः तदर्थं यद् विचेष्टितं
तत्समीक्ष प्रयुञ्जित गच्छति च विचारय। क्रिया प्रवृत्तो यह हेतु तदर्थम अर्थात क्रिया प्रवृत्ति विषये यद विशेषतम या विशेषतम अर्थात या क्रिया ताद्विद रूपा भवति तत्समीक्ष ताम क्रियाम विचेष्टितम समीक्ष्य अत्र अविचारेण गच्छति इति प्रयुञ्जीत अर्थात वर्तमान कालस्य प्रयोग तथा कुर्यात् इत्यर्थः। एतस्य भाष्यग्रन्थस्य तत्र व्याख्यानं विदधाति कैयटः हेतु प्रयोजनं गमनस्य देशांतर प्राप्तिः तदर्थं फलार्थं इह प्रतिविज्ञानात् क्षण भंग निरासे देवदत्तस्य देशांतर प्राप्तिः तत्र कमपि हेतु बिना न संभवति। यतोहि तत्र एवं कथानकमपि वर्तते वाक्यस्य प्रसिद्धिः वर्तते यत् निरुद्देश्य प्रवृत्ति कस्यचित् न भवति अतएव निर्हेतुका न संभवति इति गमन क्रियैव तस्याः निमित्तं वर्तते। तदालम्बनं च गच्छति इति प्रत्ययः अबाधितः उत्पद्यते इति सत्वं तावत् अवगम्यते क्रियायाः क्रिया सत्ता तत्र गम्यते। वर्तमानत्वाभावे च भूत भविष्यतोरपि अभाव प्रसंगः वर्तमानत्वं हि भूतत्वं भविष्यत्वं च प्रतिपद्यते। वर्तमान काले भूतस्यापि ज्ञानं भवति भविष्यत् इत्यस्यापि ज्ञानं भवति। तत्र अनेक क्षण समूहात्मकं क्रिया प्रबंध रूपं बुद्ध्वा संकल्य गच्छति इति प्रयोगः भवति। अग्रे तत्र यदा क्रिया तत्र अनुत्पन्ना वर्तते तस्मिन् समये सः तदवच्छिन्न कालः तत्र भविष्यत् कालत्वेन यदा क्रिया परिसमाप्यते तर्हि परिसमाप्त्यनन्तरः कालः तत्र भूतकालः इति गम्यते। इत्थम् अत्र भगवता भाष्यकारेण प्रतिपादितं। तत्र अपरपक्षेणापि अत्र समाधानस्य एकः पक्षः अपरः पक्षोऽपि समाधानस्य वर्तते अस्ति वर्तमानः कालः इति। अत्र कथं तस्य ज्ञानं भवति वर्तमानकालः भवति अत्र एतद् विषये उच्यते आदित्य गतिवत् नोपलभ्यते। आदित्य गतिवत् वर्तमानकालः नोपलभ्यते। अपि च अत्र श्लोकम् उदाहरन्ति विशस्य वाला इव दह्यमाना न लक्ष्यते विकृतिः सन्निपाते अस्तीति तां वेदयन्ते त्रिभावा सूक्ष्मविभावानुमितेन गम्या। अत्र विशस्य वाला विषे दह्यमाने दह्यमानापि न प्रत्यक्षं दह्यमानत्वेन अवसीयन्ते। तर्हि किं भवति तत्र अनुमाने विषान्तर्गतत्वात् तद्दाह्यतेषां दाहः प्रतीयते। तथा कारक सन्निपातः एकैक लक्षण ग्रहणे कारक सन्निपाते एकैक लक्षण ग्रहणे क्रियावेश लक्षण विकृतिः प्रत्यक्षेण तत्र न ज्ञायते। तां तु त्रिभावः अस्ति इति विनिश्चयन्त तत्र निश्चयं कुर्वन्ति शास्त्रकाराः। त्रिषु कालेषु भावः भावना येषां ते त्रिभावः योगिना ये भावनावशेन त्रीनपि कालान् योग प्रत्यक्षेण तत्र प्राप्नुवन्ति। अनेक क्षण समूहात्मकस्य कालस्य तत्र धातुवाच्यस्य अर्थस्य क्रियारूपस्य युगपद असन्निधानात् तत्र कालस्य अनुमानः भवति इति तत्र प्रतिपादितवन्तः शास्त्रकाराः। भाष्यकारेण प्रतिपादितं कैयटेन प्रतिपादितं तथैव अत्र नागेशभट्टेनापि प्रतिपादितं। नागेशभट्टः अपि तत्र एवं च अवयवरूपा समुदायरूपा च क्रियानुमान गम्यैव तात्पर्यम्। अत्र पक्षे अनुमितैक लक्षणवर्ति क्रियायां धात्र समूह रूपारोपेण वर्तमान प्रयोगः इत्याशयः इति दिक् इति तत्र नागेशभट्टोऽपि एतस्मिन् विषये प्रतिपादितवान्। इत्थं वर्तमाने लट् इति विषये तत्र आदित्य क्रियाम् आदाय अथ च राज्ञः क्रियाम् आदाय एतेषां वर्तमानादिकालानां ज्ञानं क्रियते। इत्थमत्र विचारः भगवता भाष्यकारेण विहितः। अत्रैव वयं तत्र विरमामः।
अग्रे तत्र श्वः अन्यस्मिन् सूत्रविषये व्याख्यानं भविष्यति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।